प्रियमित्राणि, स्पोकन ट्यूटोरियल इत्यस्य लिनक्स ऑपरेटिंग सिस्टम मध्ये स्वागतम्। अस्मिन् ट्यूटोरियल मध्ये वयं कतिचन मूलभूत आदेशानां विषये ज्ञास्यामः। अहम् उबुन्तु 10.4 इत्यस्य उपयोगं कुर्वन् अस्मि। भवन्तः लिनक्स ऑपरेटिंग सिस्टम इत्यस्य चालनं जानन्ति इति आशासे। यदि इच्छन्ति तर्हि तद् अधोनिर्दिष्टे जालपुटे स्पोकन ट्यूटोरियल द्वारा उपलभ्यमस्ति। अस्मिन् ट्यूटोरियल मध्ये वयम् आदेशानाम् अपि च आदेशनिर्वाहकाणां विषये ज्ञास्यामः। अनन्तरं वयं man आदेशेन लिनक्स इत्यस्मिन् कथं साहाय्यं स्वीकरणीयम् इति ज्ञास्यामः। अत्र प्रश्नः अस्ति यत् आदेशाः नाम के इति। सरलतया वक्तव्यं चेत् लिनक्स आदेशाः पदानि सन्ति येषां प्रयोगेण कतिचन कार्याणि सम्भवन्ति। लिनक्स इत्यस्य आदेशाः सामान्यतया अक्षरचतुष्टयात् अधिकाः न भवन्ति, यथा ls, who, ps इत्यादयः। आदेशाः लोअर केस मध्ये भवन्ति, अपि च ते केस सेन्सिटिव् भवन्ति। अधुना किञ्चन उदाहरणं पश्यामः। एप्लिकेशन मेनु गच्छन्तु। एक्सेसरीज़ इति चित्वा तत्र विद्यमानेषु विकल्पेषु टर्मिनल इत्यत्र नुदन्तु, अथवा टर्मिनल इत्यस्य उद्घाटनार्थं कीबोर्ड मध्ये Ctrl Alt T इति नुदन्तु। अधुना अत्र प्रॉम्प्ट इति अपि च तदनु ब्लिंकिंग कर्सर इति दृश्यते। अत्रैव अस्माभिः आदेशाः टङ्कनीयाः। who इति पदं लिखित्वा enter नुदन्तु। वयं सङ्गणके प्रविष्टानां नामानि द्रष्टुं शक्नुमः। यथार्थतया वयं केवलं who इति आदेशं चालितवन्तः, यश्च के सङ्गणकं प्रविष्टाः सन्ति इति सूचयति। परं तादृशं किं वस्तु अस्ति यत् आदेशान् कार्यरूपेण परिवर्तयति? एतत् कमाण्ड इंटरप्रेटर इत्यस्य कार्यमस्ति, यस्य शेल इत्यपि नाम अस्ति। शेल इति कश्चन कार्यक्रमः अस्ति यच्च उपयोगकर्तुः अपि च लिनक्स व्यवस्थायाः अन्तरे सम्पर्कं कल्पयति इति निर्वक्तुं शक्नुमः। एतत् अस्मभ्यं ऑपरेटिंग सिस्टम द्वारा चालयितुं सौलभ्यं कल्पयति। लिनक्स मध्ये विविधान् शेल्स् संस्थापयितुं शक्नुमः, येषां च चयनं उपयोगकर्ता स्वस्य इच्छानुसारं कर्तुं शक्नोति। लिनक्स मध्ये स्टैण्डर्ड् शेल्स् यानि सर्वदा /bin/sh इति स्थाने संस्थापितानि भवन्ति, तानि bash इति उच्यन्ते, यानि च GNU सूटे ऑफ टूल्स् मध्ये सन्ति। अस्मिन् ट्यूटोरियल मध्ये यान् आदेशान् वयं पश्यामः ते सर्वगणीयाः सन्ति, अपि च ते लघुपरिवर्तनेन सह सर्वविध लिनक्स शेल्स् मध्ये चलन्ति। एवं सत्यपि वयम् अस्मिन् ट्यूटोरियल मध्ये शेल इत्यस्य प्रदर्शनार्थं bash इत्यस्य उपयोगं कुर्मः। यतोहि bash इति किञ्चन जनप्रियं शेल अस्ति, अपि च विविधानां लिनक्स मध्ये कार्यं करोति। ओरिजिनल शेल, C शेल, कॉर्न शेल इत्येतेषु अपि बोर्न शेल्स् भवन्ति। वयं किं शेल उपयुञ्ज्महे इति द्रष्टुं टर्मिनल इत्यत्र गत्वा echo स्पेस् $शेल इति टङ्कयित्वा enter नुदामः। सामान्यतया /bin/bash इति आउटपुट भवति, यच्च bash शेल अस्ति। तत्र तावत् विविधान् शेल्स् कार्यगतान् कर्तुं बहवः प्रकाराः सन्ति। तान् अग्रिमे ट्यूटोरियल मध्ये पश्यामः। आदेशाः इत्युक्ते प्रोग्राम फाइल्स् सन्ति, ये च C इति परिभाषायां भवन्ति। फाइल्स् इत्येतानि डायरेक्टरीज़ मध्ये भवन्ति। आदेशाः कुत्र संगृहीताः सन्ति इति ज्ञातुं वयं टाइप आदेशस्य उपयोगं कुर्मः। कमाण्ड प्रॉम्प्ट इत्यत्र टाइप स्पेस् ps इति टङ्कयित्वा enter नुदामः। एतत् ps इति यथार्थतया /bin डायरेक्टरी इत्यस्मिन् संगृहीतम् अस्ति इति दर्शयति। यदा आदेशान् प्रॉम्प्ट इत्यत्र टङ्कयामः तदा शेल इत्याख्यं डायरेक्टरीज़ इत्यस्य सूच्यां विद्यमाननामसु टङ्कितं नाम अन्विषति। यदि तुल्यं फाइल प्राप्यते तर्हि तदनुगुणं कार्यं निरुह्यते, नो चेत् कमाण्ड नोट् फाउण्ड इति एरर् दर्शयति। अन्विष्टा डायरेक्टरीज़ इत्यस्य सूची path वेरिएबल द्वारा स्पष्टरूपेण उक्तमस्ति। अस्य विषये वयम् अग्रे पश्यामः। अधुना यदि वयं सूचीं द्रष्टुम् इच्छामः तर्हि echo स्पेस् $path इति कैपिटल मध्ये टङ्कयित्वा enter इति नुदामः। यदा आदेशानां विषये चर्चा भवति तदा मुख्यतया ज्ञातव्यः अंशः इत्युक्ते लिनक्स आदेशाः द्विधा विभज्यन्ते: एक्स्टर्नल आदेशाः
इंटरनल आदेशाः च इति। अत्र एक्स्टर्नल आदेशानाम् अस्तित्वं फाइल अथवा प्रोग्राम रूपेण भवति। लिनक्स मध्ये बहवः आदेशाः एवमेव सन्ति, परं कतीनाञ्चन आदेशानां कार्यान्वयनं शेल इत्यस्य अन्तः लिखितं भवति, अपि च ते प्रत्येकं फाइल रूपेण न भवन्ति। एते एव इंटरनल आदेशाः। इको इति आदेशः, अस्य विषये वयम् अनन्तरं पश्यामः। वास्तवेन एषः कश्चन इंटरनल आदेशः अस्ति। टर्मिनल इत्यत्र गत्वा आदेशं टङ्कयन्तु। टाइप स्पेस इको इति टङ्कयित्वा एंटर नुदन्तु। फलितरूपेण इको इत्येतत् शेल बिल्ट इन इति दृश्यते। अत्र फाइल इत्यस्य नाम न दृश्यते, अपि तु इको इति आदेशस्य व्यवस्थापनं शेल इत्यस्मिन् अन्तर्गतम् इति दृश्यते। अतः एतत् अन्तस्थादेशः इत्युच्यते। आदेशानां संरचना इत्येतदपि कश्चन प्रमुखः ज्ञातव्यः अंशः अस्ति। आदेशाः एकपदे अनेकपदेषु वा भवितुमर्हन्ति, अपि च ते व्हाइट स्पेस इत्यस्य उपयोगेन भिन्नाः तिष्ठन्ति। यत्र अनेकपदानि सन्ति तत्र प्रथमपदम् आदेशः भवति, अपि च अवशिष्टानि आर्ग्युमेंट्स् भवन्ति। आर्ग्युमेंट्स् इत्येतानि ऑप्शन्स् अथवा एक्सप्रेशन्स् अथवा फाइल्स् इत्येतेषां नामानि भवन्ति। प्रयुक्तविकल्पस्य आधारेण एकः आदेशः विविधानि कार्याणि निर्वहति। ते सामान्यतया एकेन अथवा द्वाभ्यां माइनस् इति चिह्नाभ्यां दर्शितं भवति, यस्य च यथाक्रमं शॉर्ट अपि च लॉंग इति नाम अस्ति। टर्मिनल विंडो इत्यत्र गत्वा आदेशं लिखित्वा तस्य फलितांशं पश्यन्तु। टर्मिनल विंडो इत्येतत् मार्जयितुं क्लियर इति टङ्कयन्तु। एलएस इति टङ्कयित्वा एंटर नुदन्तु। पुनः क्लियर इति टङ्कयित्वा एंटर नुदन्तु। एलएस स्पेस -a इति टङ्कयित्वा एंटर नुदन्तु। टर्मिनल विंडो इत्येतत् मार्जयितुं क्लियर इति लिखन्तु। अधुना एलएस स्पेस -all इति टङ्कयित्वा एंटर नुदन्तु। टर्मिनल इत्येतत् मार्जयितुं क्लियर इति टङ्कयन्तु। अधुना एलएस स्पेस -d इति टङ्कयित्वा एंटर नुदन्तु। अस्मिन् स्तरे कथं विकल्पानां परिवर्तनेन आदेशानां व्यवहारः परिवर्त्यते इति केवलं जानीमः। लिनक्स मध्ये बहवः आदेशाः सन्ति। प्रत्येकमपि आदेशस्य विविधाः विकल्पाः सन्ति। आदेशाः संयुक्तरूपेण अपि भवितुमर्हन्ति। अस्य विषये अनन्तरं पश्यामः। सर्वमपि कथं स्मरणे स्थापयितुं शक्यम्। वास्तविकतया स्मरणे स्थापनीयमित्यपि नास्ति, यतोहि लिनक्स मध्ये समीचीना ऑनलाइन हेल्प व्यवस्था अस्ति। सिस्टम मध्ये विद्यमानानाम् आदेशानां विषये man इति आदेशः विवरणं ददाति। उदाहरणार्थं ls इति आदेशस्य विषये ज्ञातव्यं चेत् टर्मिनल इत्यत्र गन्तव्यं भवति। अपि च man इति आदेशं ls इति आर्ग्युमेंट् सह टङ्कयन्तु, अर्थात् man स्पेस ls इति टङ्कयित्वा एंटर नुदन्तु। ततः बहिरागन्तुं q इति नुदन्तु। man इत्येतत् सिस्टम् इत्यस्य किञ्चन मैन्युअल् पेजर अस्ति। man इति आदेशाय दीयमानं प्रत्येकमपि आर्गुमेंट सामान्यतया प्रोग्राम, यूटिलिटी, फंक्शन इत्यस्य वा नाम भवति। आर्गुमेंट अनुसारं मैन्युअल् पेज अन्विष्य दर्श्यते। यदि विभागः सूच्यते तर्हि man आदेशः तस्मिन् विभागे केवलम् अन्विष्यति। सूचनाभावे सति सम्पूर्णं पूर्वनिर्दिष्टानुसारम् अन्विष्यति। अपि च यद्यपि बहूनि पृष्ठानि सन्ति तथापि प्रथमपृष्ठं दर्शयति। भवन्तः man इति आदेशमुपयुज्य एव man आदेशस्य विषये अधिकं ज्ञातुं शक्नुवन्ति। टर्मिनल इत्यत्र गत्वा man स्पेस man इति टङ्कयित्वा एंटर नुदन्तु। बहिरागन्तुं q इति नुदन्तु। man इत्यस्मिन् आदेशे बहवः विकल्पाः सन्ति। तेषु कतिचन प्रमुखान् अंशान् वदामि। कदाचित् वयं चिकीर्षितं कर्तुम् आदेशान् न जानीमः, तदा अस्माभिः किं करणीयम्? man इत्येतत् -k इति कञ्चन विकल्पं प्रददाति। एषः किञ्चन मुख्यपदं स्वीकृत्य आदेशसूचीं तस्य संक्षिप्त उद्देश्यं च प्रददाति। यथा कस्यचन डायरेक्टरी इत्यस्य रचनायै निर्दिष्टम् आदेशं यदा न जानीमः तदा वयं
आदेशस्य प्रॉम्प्ट इत्यत्र गत्वा man स्पेस् -k स्पेस् डायरेक्टरीज़ इति टङ्कयित्वा enter इति नुदामः। अधुना वयम् अस्मभ्यं यद् अपेक्षितं तत् द्रष्टुं प्रत्येकमपि आदेशम् अन्वेष्टुं शक्नुमः। समानं विषयम् apropos इति आदेशम् उपयुज्य अपि साधयितुं शक्नुमः। प्रॉम्प्ट मध्ये apropos स्पेस् डायरेक्टरीज़ इति टङ्कयित्वा enter नुदन्तु, फलितं पश्यन्तु। कदाचित् अस्मभ्यं अधिकविवरणस्य अपेक्षा न भवति, केवलम् आदेशः किं करोति इति ज्ञातव्यं भवति। तदर्थं वयं व्हाटिस् अथवा man -f इति आदेशम् उपयोक्तुं शक्नुमः। एतद्द्वयमपि आदेशमधिकृत्य संक्षिप्तविवरणं प्रददाति। टर्मिनल इत्यत्र गच्छन्तु, मार्जयितुं clear इति टङ्कयन्तु। अधुना व्हाटिस् स्पेस् ls इति टङ्कयित्वा enter नुदन्तु। कतिपयेषु आदेशेषु बहवः विकल्पाः भवन्ति। आदेशस्य विकल्पानां सूचीं प्राप्तुं -help इत्यस्य विकल्पस्य उपयोगं कुर्मः। अधुना प्रॉम्प्ट इत्यत्र गत्वा ls स्पेस् -help इति टङ्कयित्वा enter नुदन्तु। उपरि गत्वा वयं मैन्युअल् पेज मध्ये विद्यमानान् सर्वान् अपि विकल्पान् द्रष्टुं शक्नुमः। अलमतिविस्तरेण स्पोकेन ट्यूटोरियल् इत्ययं प्रकल्पः टाल्क् टु अ टीचर इत्यस्य प्रकल्पस्य भागः अस्ति, यस्य विषये राष्ट्रिय साक्षरता मिशन इति संस्था ICT इत्यस्य माध्यमेन कर्तुं समर्थितवती अस्ति। अधिकविवरणं निम्नलिखिते जालपुटे उपलभ्यमस्ति। अस्य प्रतेः अनुवादकर्त्री संस्कृतभारती अस्ति। अस्य प्रवाचकः देहलीतः वासुदेवः अस्ति। ट्यूटोरियल् इत्यस्मिन् भागं गृहीतवद्भ्यः सर्वेभ्यः धन्यवादाः।